श्रीगुरुभ्यो नमः। नमः सर्वेभ्यः। टीं त्रयी प्रति सर्वेषां स्वागतम्। नवरात्रदिनेषु अद्य सप्तमं दिनम्। अद्य देव्याः स्वरूपं भवति कालरात्री इति। कालरात्री इति नाम्ना सह अन्यदपि नाम देव्याः प्रसिद्धं रक्तबीजः इति। कालरात्री इति स्वरूपं रक्तबीजः इत्येतच्च स्वरूपं युगपदेव अस्यां कथायां वयं पश्यामः। शुम्भनिशुम्भासुरयोः सैन्यं देव्याः उपरि आक्रमणं कर्तुम् आगतमासीत्। तत्र रक्तबीजासुरस्य आगमनात् प्राक् चण्डमुण्डयोः आगमनं भवति। चण्डमुण्डयोः संहारं कात्यायनी कृतवती। अतः सा चामुण्डेश्वरी इत्यपि नाम्ना प्रसिद्धा दृष्टा। तदनन्तरं तस्याः उपरि आक्रमणं कर्तुं यदा रक्तबीजासुरः समागच्छति तस्य नाशनार्थं देवी यत् स्वरूपं स्वीकृतवती तदेव स्वरूपं भद्रकालीस्वरूपं। पूर्वमपि यदा शैलजास्वरूपकाले कौशिकीस्वरूपेण कालिकामूर्तिः उत्पन्ना सा एव अद्य विशेषेण भद्रकालीस्वरूपम् अथवा कालरात्रिस्वरूपं स्वीकरोति इति अवगन्तुं शक्नुमः। तस्याश्च स्वरूपम् अनेन श्लोकेन वर्णितं दृश्यते। एकवेणीजपाकर्णपूरा नग्नाखरा स्थिता लम्बोष्ठीकर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोहलता कण्टकभूषणा वर्धन्मूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। एताभ्यां श्लोकाभ्यां देव्याः स्वरूपं विशेषेण वर्णितं पश्यामः। यदा रक्तबीजासुरः देव्या सह युद्धं कर्तुं समागच्छति तस्य राक्षसस्य शिरः कर्तयति देवी। परन्तु तस्य शिरःकर्तनानन्तरं तस्य रक्तस्य पातः यत्र यत्र भवति, एकैकः रक्तबिन्दुः यस्मिन् यस्मिन् भूप्रदेशे पतति तस्मात् भूप्रदेशात् पुनः रक्तबीजासुरः एकः नूतनः उत्पद्यते स्म। यावन्तः रक्तबिन्दवः भूमौ पतन्ति स्म तावन्तः रक्तबीजासुराः दृश्यन्ते स्म। अतः महान्तः रक्तबीजासुराः देव्याः उपरि आक्रमणं कर्तुं समागताः। तेषां सर्वेषामपि हस्ते गदा आयुधरूपेण आसीत्। सर्वेपि अन्ये रक्तबीजासुराः मूलरक्तबीजासुरस्य यावती शक्तिः आसीत् तामेव शक्तिं धृत्वा देव्याः विरुद्धं युद्धं कर्तुं समागताः। तावत्सङ्ख्याकान् रक्तबीजासुरान् दृष्ट्वा देवी कालरात्रिस्वरूपेण अद्यतनं स्वरूपं धरति इति पश्यामः। सा च रक्तबीजासुरस्य शिरः कर्तयन्ती तस्य रक्तं यथा भूमौ न पतेत् तथा स्वयमेव समग्रमपि रक्तं पिबति। तथा च यदा कालरात्रिस्वरूपेण देवी रक्तबीजासुरस्य रक्तप्रवाहः यथा भूमौ न स्यात् तथा स्वयमेव समग्रं तस्य रक्तं पीत्वा तस्य संहारं करोति। तादृशं रक्तबीजासुरस्य हननं कृतवती इति रक्तबीजः इति स्वरूपेण अद्य कालरात्रिः पूज्यते। एवमेव अद्य नवरात्रस्य प्रथमदिनादारभ्य यः साधकः अस्यां पूजायां निरतः वर्तते तस्य मनः अद्य सहस्रारचक्रं प्राप्नोति। अतः तादृशस्य साधकस्य कृते सकलाः अपि सिद्धयः अद्य सिद्ध्यन्ति इति सम्प्रदाये पश्यामः। सा च कालरात्रिः अद्य अस्मान् सर्वान् त्रैशीष्टा इत्याशासे। पुनर्मिलामः अग्रिमे चित्रणे। धन्यवादः।